आगमः इडागमः अस्ति तत्र इडागमस्य लोपः अपि भवति अन्यप्रत्ययः इदानीं विभाजि इत्यत्र मम तत् क्लियर् अभवत् तत्र निच् अस्ति निच् विभाजयति इति अस्ति खलु तत्र निच् अस्ति खलु निच् निच् प्रत्ययान्तः शब्दः तस्य नि नि निच् आगमः अस्ति तस्य लोपः भवति नि रैट् अस्तु स्पष्टम् अभवत् वा कस्यापि संशयः नास्ति खलु अर्थात् विश्वसितृ इति अस्ति इटागमः अस्ति तत्र तस्य इटागमस्य लोपः अपि भवति अन्यप्रत्ययः अपि भवति विभाजयितृ इत्यस्य नि अस्ति निच् अस्ति तस्य निचः लोपः भवति अन्यप्रत्ययश्च भवति विभाजयितुः धर्म्यं वैभाजिकम् वैभाजिकम् अस्तु वैभाजित्रम् इति रूपं भवति अग्रे गच्छामः अवक्रयः अवक्रयः इति सूत्रम् अवक्रयः इत्युक्ते कस्मिन् अर्थे षष्ठी समर्थ तस्य इति अनुवर्तते तस्य इति षष्ठी ठक् अवक्रयः नाम किं वदामः यदा राजग्राह्यं द्रव्यम् इति अवक्रयः राजग्राह्यं द्रव्यं टैक्स् राजग्राह्यं द्रव्यं तत्र यः कोऽपि आपणः भवति तस्य एकः करः भवति खलु तत् करस्य नाम आपणिक इति अस्ति आपणस्य अवक्रयः आपणस्य अवक्रयः किं भवति आपणिकः आपणस्य अवक्रयः राजग्राह्यं द्रव्यमिति अवक्रयः इति यदा आपणेषु यः तत्र कार्यं करोति यदा इदानीं सेल्स् टैक्स् इत्यादिकं वयं वदामः खलु तद् वस्तुतः आपणिकः इति आपणिकः इत्यस्य सः अर्थः षष्ट्यन्तात् ठक् स्यात् अवक्रये अर्थे षष्ट्यन्तात् ठक् स्यात् अवक्रये अर्थे षष्ट्यन्तशब्देभ्यः भवति इत्यर्थः तर्हि आपणस्य अवक्रयः आपणिकः आपणशब्दात् राजग्राह्यं द्रव्यम् अवक्रयः विवरणमपि अत्र दत्तं राजग्राह्यं धनं राजग्राह्यं द्रव्यं नाम धनम् इत्यर्थः राजग्राह्यं धनं स्पष्टः अस्ति खलु आपणशब्दात् ठक् ईक इति सर्वं यदा भवति अनन्तरं तदस्य पण्यम् इति पण्यं नाम किं भवति पण्यं नाम किं वदामः तस्य पणनम् इति अस्ति खलु पणनम् इति यदुच्यते क्रयविक्रयार्थं तद् यद् किं वदति यद् यस्य विक्रयणार्थं यत्किमपि अस्ति तस्य हस्ते तद् पण्यम् इत्युच्यते पण्यं नाम विक्रयणयोग्यं यदस्ति तद् पण्यं यदा अपूपाः पण्यम् अस्य इति आपूपिकः तस्य विक्रयणवस्तु अपूपाः सन्ति यः अपूपानां विक्रयणं करोति सः पण्यं नाम विक्रयणवस्तु इत्यर्थः अर्थात् यदा भवन्तः यदा पाणिपूरी इत्यादिकं विक्रयणं करोति सः तादृशः भवति अपूप अस्ति खलु तदपि अपूप अस्ति गोल् भवति तर्हि अपूपिकः सः अपूपिकः तस्य पण्यम् एतदस्ति पण्यमिति विक्रयणवस्तु इत्यर्थः
अपूपाः पण्यम् अस्य आपूपिकः इति अस्ति। एवम् अग्रे यदा भवन्तः तेन किं यदा एवं पण्यम् इत्यर्थे तत् सूत्रार्थः तु स्पष्टं। तदस्य पण्यम् इत्यर्थे किं भवति? तदस्य पण्यम् इत्यर्थे अस्मिन् अर्थे तदस्य पण्यम् इत्यर्थे प्रथमान्तात् ठक् इत्यस्तः। प्रथमान्तशब्दात् ठक्। क्रेतव्यं द्रव्यं पण्यं पश्यतु अत्र दत्तमस्ति। क्रेतव्यं द्रव्यं पण्यम् इत्युच्यते। क्रेतव्यं द्रव्यं पण्यम् इत्युच्यते। लवणात् ठञ् लवणात् ठञ् इति अग्रिमं सूत्रम्। लवणात् ठञ् लवणशब्दः तदस्य पण्यम्। यः लवण पुरातनकाले लवणस्य केवलं विक्रेता भिन्नः आसीत्, इदानीन्तनकाले न भवति। पुरातनकाले यः लवणस्य विक्रयणं करोति सः लावणिकः। लवणम् अस्य पण्यम् इत्यर्थे सः लावणिकः। लावणिकः पश्यतु, लवणशब्दात् लावणिकः। लवणशब्दात् लावण्यम् इत्यपि भवति। लावण्यं नाम सौन्दर्यम् इत्यर्थः, परन्तु तत्र लवणशब्दादेव तस्य अपि अति भवति। लवणात् ठञ् तदस्य पण्यम् इत्येव इति। तदस्य पण्यम् इत्यर्थे लवणशब्दात् ठञ् प्रत्ययः स्यात्। ठञ् प्रत्ययः स्यात्। लवणस्य पण्यम् इत्यर्थः। लवणम् अस्य पण्यम् इत्यर्थः। लवणम् अस्य पण्यम्। विशेषतया वक्तव्यं किमपि नास्ति। लवण ठञ् आदिवृद्धि इक आदेशः लावणिकः। लावणिकः शब्दः इतः पूर्वमपि अस्माभिः कृतः। लावणिकः शब्दः इतः पूर्वमपि आगतः शब्दः भिन्ने अर्थे। किसरादिभ्यष्ठन् किसरादिगणः। किसरादिगणपठितशब्देभ्यः किं भवति? तत्र किसर, नरद, नलद, क्या रे किं किमस्ति तत्र? किसर, नरद, नलद, स्थागल, तगर, गुग्गुलु, उशीर, हरिद्रा, हरिद्रु, वर्गो इति किसरादिगणः। तेभ्यः शब्देभ्यः किसरादिगणपठितशब्देभ्यः किसरं नाम सुगन्धद्रव्यम् इत्यर्थः। किसरो नाम सुगन्धद्रव्यं किसरः। किसरः यस्य पण्यमस्ति, पण्यम् इत्यर्थे भवति। तत्र तदस्य पण्यम् इत्यर्थे तद्धितः एतत् सर्वं यथा पूर्वं भवति। किसरः अस्य पण्यम् इत्यर्थे किं भवति? तदस्य पण्यम् इत्यर्थे ष्ठन् प्रत्ययः भवति। तदस्य पण्यम् इत्येव। तदस्य पण्यम् इत्यर्थे किसरादिभ्यः किसरादिपठितशब्देभ्यः ष्ठन् प्रत्ययः भवति इत्यर्थः। ष्ठन् प्रत्ययः भवति। ष्ठन् प्रत्ययः भवति। तर्हि कथं भवति? किसरशब्दात् ष्ठन् प्रत्ययः भवति चेत् किं भवति पश्यामः। षित्वात् ङीष किसरिकी इति शब्दः। तत्र अन्यशब्दाः अपि सन्ति। पश्यतु, किसर, किसर, उशीर, नलद इत्यादि किसरादयः सर्वे सुगन्धद्रव्यविशेषवाचिनः इति। पर्फ्यूम्स् भिन्न भिन्न प्रकारस्य विशेषवाचिनः। किसर इति एकः प्रकारः, उशीर इति अपरः प्रकारः, नलद इति अपरः प्रकारः। एवं भिन्न भिन्न भिन्न। यदा भवन्तः यदा फोग् इति वदन्ति खलु, फोग् इति तद् दृश्यते सर्वदा अड्वर्टैस्मेण्ट् मध्ये दृश्यते। तादृश भिन्न भिन्न प्रकारस्य। तत्र किं चलति इदानीम् इति पृच्छति एकः, वदति अत्र फोग् चलति इति वदति। तथा अस्ति एतत् सर्वं। किसरिकी इति शब्दः।
किसर शब्दात् ष्ठन् षित् अस्ति इति भवन्तः जानन्ति षित् गौरादिभ्यश्च इति ङीषु भवति तत्र किसर ठ किसर इका यस्य इति च इति कारणं किसरिका स्त्रीत्वयोक्षायां षित् गौरादिभ्यश्च इति सूत्रेण ङीषु प्रत्ययः तर्हि किसरिकी इति रूपं भवति स्त्रीलिङ्गे किसिरिकी इति रूपं भवति पुनः सुप्रत्ययस्य हल्ङ्यादिलोपे किसिरिकी इति शब्दः किसर उशीर नलद इत्यादि किसरादयः सर्वे सुगन्धिद्रव्यविशेषवाचिनः शलालुनो अन्यतरस्याम् इति सूत्रम् शलालुनो अन्यतरस्याम् शलालुकः शलालुकी इति शलालु शब्दः अस्ति शलालु शब्दः नाम तत्र किमस्ति सुगन्धपदार्थस्य विक्रयणं यः करोति सोऽपि शलालुकः शलालु इत्युक्ते सुगन्धद्रव्यं शलालु शब्दस्य अर्थः सुगन्धद्रव्यं शलालुकं पण्यं शलालु पण्यम् अस्य इति शलालुः पण्यम् अस्य इति अथवा अस्याः वा पुल्लिङ्गे स्त्रीलिङ्गे वा स्त्री अपि आपणं स्थापयितुं शक्नोति तत्र शलालुकः पुल्लिङ्गेऽपि भवितुमर्हति शलालु विक्रयणं या स्त्री करोति सा शलालुकी भवति शलालुकस्य पत्नी वा न शलालुकस्य पत्नी नास्ति तत्र एवं भवति तर्हि तत्र शलालुनः अन्यतरस्याम् इति उक्तं ष्ठन् प्रत्ययः अपि भवति ठक् प्रत्ययः अपि भवति शलालु शब्दात् पण्यमस्य शलालुः पण्यम् अस्य इत्यर्थे शलालु शब्दात् किं किं भवति तत्र किं शलालु शब्द ष्ठन् प्रत्ययः अपि भवति ठक् प्रत्ययः अपि भवति ष्ठन् प्रत्ययः भवति चेत् आदिवृद्धिः न भवति शलालुकः इति रूपं भवति शलालु इति क प्रत्ययः भवति तत्र क आदेशः भवति इसुसुत्कान्तात् क तत्र उ प्रत्ययान्त शलालु अस्ति खलु इसुसुत्कात् कः इति तत्र क भवति शलालुक स्त्रीत् प्रत्यये स्त्रीलिङ्गे शलालुकी इति भवति ङीष् षित् गौरादिभ्यश्च पुनः ठक् प्रत्ययः भवति चेत् समानं तत्रापि क भवति इसुसुत्कात् कः क प्रत्ययः भवति क आदेशः भवति आदिवृद्धिः भवति शालालुक सुप्रत्ययरुत्ते विसर्गे शालालुक स्त्रीलिङ्गे तु तत्र किं भवति ठक् अस्ति खलु शालालुकी इति भवति शालालुकी शलालुः किं भवति सुगन्धिद्रव्यविशेषः शिल्पमिति कला शिल्पमिति कला प्रावीण्यं तत्र किं किं भवति तदस्य ठक् तद्धिताः इत्यादिकम् अनुवर्तते मृदङ्गवादनं शिल्पम् अस्य इति मार्दङ्गिकः तदस्य शिल्पम् इत्यर्थे प्रथमान्तात् ठक् इत्यर्थः शिल्पं नाम क्रियासु कौशलं शिल्पं शिल्पं नाम क्रियासु कल्पलं यदा मृदङ्गवादनक्रियायां यः कुशलः अस्ति शिल्पमस्ति तस्य सः मार्दङ्गिकः मार्दङ्गिकवैणविकौ इति अस्ति वीणा यदि तत्र अस्ति खलु मार्दङ्गिकवैणविकौ इति द्वन्द्व समासे मार्दङ्गिकाश्च वैणविक किमस्ति द्वन्द्वश्च प्राणितूर्यस्तेनाङ्गानां
तत्र मार्दङ्गिकवैणविकौ इति न समाहारः अस्ति खलु मार्दङ्गिकवैणविकम् मार्दङ्गिकवैणविकम् इति मृदङ्गवादनविषयकम् इत्यर्थः मृदङ्गवादनविषयकं शिल्पम् अस्य मृदङ्गशब्दः अत्र लक्षणया स्वीकर्तव्यम् इति मृदङ्गशब्दः लक्षणया मृदङ्गवादनविषयकः इति भावः तर्हि पश्यतु मृदङ्गवादनं शिल्पम् अस्य इत्यर्थे मृदङ्गवादनं शिल्पम् अस्य इत्यर्थे मृदङ्गशब्दात् कः प्रत्ययः ठक् प्रत्ययः आदिवृद्धि इक आदेशः मृदङ्ग किं भवति मार्दङ्ग भवति आदिवृद्धि भवति मृ मार् भवति मृदङ्ग मार्दङ्ग इक यस्य यदि च इति अकारलोपः मार्दङ्गिक इति शब्दः सुप्रत्ययरुत्ते विसर्गे मार्दङ्गिकः इति खण्डद्वयम् अभवत् इदानीम् अत्र वयं तिष्ठामः